Hare Krishna Shobha Mataji. Can you make me co-host? Netravati Mataji, put your chapter number, no? Rename and put your chapter number in front of your name. Hare Krishna Shobha Mataji. ಹರೇ ಕೃಷ್ಣ ಮಾತಾಜಿ. ಓಕೆ, ಚೆಕ್ ನೀವು ಅಂತ ಹೇಳಿ ಅದಕ್ಕೆ. ಇಲ್ಲ ನಾನೇ.
Hare Krishna, dear devotees. I welcome all of you on behalf of ISKCON Mangaluru to this Shloka recitation program. So today is very, very auspicious day. On this auspicious day of Ekadashi, we are going to recite the entire 700 shlokas, which directly came from Lord's lotus mouth. So it's very auspicious to recite Bhagavad Gita shlokas with the association of devotees on Ekadashi day. So please stay muted and follow the reciter. As usual, at the end of each chapter, all of us will recite Hare Krishna Mahamantra twice and continue to the next chapter. So now let us start with the prayer. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Ajnanatimidandhasya Jnananjanashalakaya Chakshurvanmilitam Yena Tasmai Shri Gurave Namaha. Shri Chaitanya Manobhishtam Sthapitam Yena Bhutale Swayam Rupaha Kada Mahyam Dadati Swapadantikam Vandeham Shri Guruho Shri Yuta Padakamalam Shri Gurun Vaishnavamscha Shri Rupam Sagrajatam Sahagana Raghunathanvitam Tam Sajivam Sadvaitam Savadhutam Parijana Sahitam Shri Krishna Chaitanya Devam Shri Radha Krishna Padan Sahagana Lalita Shri Vishakhanvitamscha Nama Om Vishnu Padaya Krishna Prestaya Bhutale Shrimate Bhakti Vedanta Swamin iti namine Namaste Saraswate Deve Gauravani Pracharine Nirvishesha Shunyavadi Paschatya Deshatarine. He Krishna Karuna Sindhu Dinabandhu Jagatpate Gopesha Gopika Kanta Radha Kanta Namostute Tapta Kanchana Gaurangi Radhe Vrindavaneshwari Vrishabhanasute Devi Pranamami Hari Priye Vancha Kalpatarubhyascha Kripa Sindhubhya Evacha Patitanam Pavanebhyo Vaishnavebhyo Namo Namaha. Jai Shri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadhara Shri Vasadi Gaurabhakta Vrinda. Hare Krishna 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 Hare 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 Rama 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 Hare Hare. Hare Krishna. Let us start with Gita Mahatmya. Hare Krishna Shobha Mataji. Can you start Gita Mahatmya? Do you have Gita Mahatmya? I have Mataji. I can share now. Yes, I'll stop sharing. You can start, Mataji. 1 minute. Yeah, requesting all the reciters, please rename, means add your name, add your chapter number to your name. You can rename your name with the chapter number, and you can raise your hand so that it would be easy for me to locate. Yes, Mataji, you can start. Is it visible, Mataji? Yes, yes. Atha Gita Mahatmya Gita Shastram Idam Punyam Ya Patet Prayatat Puman Vishnu Padam Avapnoti Bhaya Shoka Divajitaha. One who with a regulated mind recites with devotion this Bhagavad Gita scripture, which is the bestower of all virtue, will attain to a holy abode such as Vaikuntha, the residence of Lord Vishnu,
which is always free from the mundane qualities based on their fear and lamentation. Gita Dhyanashilasya Pranayama Parasya Cha Naiva Santi hi Papani Purva Janma Kritani Cha. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. Maline mochanam pumsam jalasnanam dine dine sakrit gitamrita snanam samsara malanashanam. One may cleanse himself daily by taking a bath in water. But if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Gita sugita kartavya kim manye shastravestare yasavyam padmanabhasya mukha padmad vinesrita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literatures, and especially because it is spoken by the Supreme Personality of Godhead. Paratamrita sarvasam Vishnu vakrad vinisritam Gita gangodakam pitva punarjanmana vidyate. By drinking the Ganges waters of Gita, the divine quintessence of the Mahabharata emanating from the holy lotus mouth of Lord Vishnu, one will never take rebirth in the material world again. In other words, by devotionally reciting the Gita, the cycle of birth and death is terminated. Sarvopanishadodgavo Dogda Gopalanandana Pato Vatsa Sudhir Bhokta Dugdam Gita Amrutam Mahat. All the Upanishads are like a cow, and the milker of the cow is Lord Sri Krishna, the son of Nanda. Arjuna is the calf, the beautiful nectar of the Gita is the milk, and the fortunate devotees of the theoretical intellect are the drinkers and the enjoyers of that milk. Ekam Shastram Devaki Putra Geetam Eko Devo Devaki Putra Eva Eko Mantrasya Tasya Namani Yani Karmapi Ekam Tasya Devasya Seva. There need be only one holy scripture, the divine Gita, sung by Lord Sri Krishna. Only one worshipable Lord, Lord Sri Krishna. Only one mantra, his holy names. And only one duty, devotional service unto the supreme worshipable Lord, Sri Krishna. Hare Krishna. Hare Krishna, Mataji. Please Hare Krishna. start sharing the screen from chapter 1. Sure, Mataji. Yes, Akshata Shanay. Is it visible, Mataji? Yes. Yes, please unmute. Hare Krishna Mataji. Hare Krishna. Shri Krishna Paramatmane Namaha. Atha Srimad Bhagavad Gita Pratamodhyayah Arjuna Vishada Yogaha Dhritarashtra Uvacha Dharmakshetre Kurukshetre Samavetaayuyusavaha Mamakaha Pandavaschaiva Kima Kurvata Sanjaya Sanjaya Uvacha
दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यम् उपसंगम्य राजा वचनमब्रवीत्। पश्यैतां पाण्डुपुत्राणाम् आचार्या महतीं जमूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः। दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः। युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः। अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तन्ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूरः मदर्थे त्यक्तजीवितः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थितः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्योचे शङ्खं दद्मौ प्रतापवान्। ततः शङ्खाश्च भैर्यश्च प्रणवानकगोमुखः सहसैवाभ्यहन्यन्त सशब्दस्तो मूलोऽभवत्। ततः श्वेतैर्हरैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदद्मतुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः। अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकीश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः प्रतिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मो पृथक् पृथक् सघोषोतार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन्। अत व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते। अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मे अच्युत यावदेता निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् वेक्षेऽहं य एतेऽत्र समागतः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः। संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति तत्र पश्य स्थितान् पार्थः पितनत पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि
तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपाय परयाविष्टो विषीदन्निदम् अब्रवीत्। अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं सुरंसते हस्तात् त्वक् चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षी विजयं कृष्ण न च राज्यं सुखानि च किं नो राजेन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगाः सुखानि च त इमे वस्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्यः पितरः पुत्राः तथैव च पितामहः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नो मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीति स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः तस्मान्नर्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः श्याममाधवः यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापदस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनः धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वास्नेय जायते वर्णशङ्करः शङ्करो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियः दोषैरेतै कुलज्ञानां वर्णशङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वतः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुमा हौ महत्पापं कर्तुं व्यवसिता वयं यद्राजसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामु प्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वार्जुन सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य शशरं चापं शोकसंविघ्नमानसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः। हरे कृष्णा हरे कृष्णा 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 हरे राम हरे कृष्णा देविका माताजी स्टार्ट ಮಾಡಿ हरे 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 राम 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 हरे कृष्णा देविका माताजी स्टार्ट ಮಾಡಿ ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ Sorry, Mataji, I was in mute. अथ द्वितीयोऽध्यायः संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विशदन्तीम् इदं वाक्यम् उवाच मधुसूदनः
श्रीभगवान् उवाच कुतस्वाकश्मलम् इदं विषमे समुपस्थितम् अनार्याजुष्टम् अस्वर्गम् अकीर्तिर्गर्वम् अर्जुन क्लैब्यं मास्मगं पार्थ नैतत्त्वय्य उपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप अर्जुन उवाच कथं भीष्मम् अहं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूर्वार्हावरिसूदन गुरून् हत्वा हि महानुभावन् श्रेयो भोक्तुं भैक्षम् अपि हलोके हत्वार्थकामांस्तु गरूनिहैव भुजेय भोगा रुधिरप्रदिग्धान् नाचैतद्विद्मः कतरन्नु गरीयः यद्वा जयेम यदीव नो जयेयुः यानेव हत्वा न जीजीविषामः सेवा स्थिता प्रमुखे दार्तराष्ट्रः कार्पण्यदोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेतः यश्चेयसा निश्चितं ब्रूहि तन्मे शिष्यास्तेऽहं शाधि मां त्वां प्रपन्नं नहि प्रपश्यामि मम अपुन्द्यात् यश्चोकमृच्छोषणम् इन्द्रियाणम् अवाप्य भूमावसपत्नमृदं राज्यं सुराणम् अपि चातिमात्यम् संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्तप न योत्स्या इति गोविन्दम् उक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोर्भयोर्मध्ये विषिदन्तीम् इदं वचः श्रीभगवान् उवाच अशोन्यो अन्वशोचस्वं प्रज्ञावादंश्च भाषसे गतासु न अगातुंश्च नानुशोचन्ति पंडिताः नात्वेवाहं जातु नासं न त्वं नेमि जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मानि यथा देहे कुमारौ यौवनं जरा तथा देहान्तरा प्राप्तिर्धीरस्तत्र न मुह्यति मातृस्पर्शास्तु कौन्तेय शीतोष्णा सुखदुःखदाः आगामपायिनो नित्याः तां स्थितक्षस्व भारत यं हि न व्यत्ययन्ते ते पुरुषं पुरुषऋषभ समादुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावः न भावो विद्यते सतः उभयोरपि दृष्टान्तः त्वनायोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशम् अव्ययस्तस्य न कश्चित् कर्तुं अर्हति अन्तवन्ता इमे देहा नित्यसोक्ता शरीरिणः अनाशीनो प्रमयस्य
तस्माद्युध्यस्व भारत। य एनं वेति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतः न्यायं हन्ति न हन्यते। न जायते म्रियते वा कदाचित् न्यायं भूत्वा भविता वा न भूयः। अजो नित्यशाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे। वेद अविनाशिनं नित्यं यागेनम् अजम् अव्ययम् कथं सा पुरुषः पार्थ कं घातीयते हन्तिकम्। वासंसि जीर्णानि यथा विहाय नवानि गृणते नरोपराणि तथा शरीराणि विहाय जीर्णन्या अन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्तापः न शोषयति मारुतः। अच्छोद्योऽयम् आद्योऽयम् अक्लोद्योशोष्य एव च नित्यसर्वगता स्थाणुः अचलोऽयं सनातनः। अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयम् उच्यते। तस्मादेवं विदित्वैनं नानुशोचितं हर्हसि। अत चैनं नित्यजातं नित्यं वा मनसे मृतं तथापि त्वं महाबाहुः नैवं शोचितं हर्हसि। जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्माद् अपरिहार्येऽर्थे न त्वं शोचितं हर्हसि। अव्यक्तादीनि भूतानि व्यक्तं ध्यानि भारत अव्यक्तानि धनानैव तत्र का परिदेवना। आश्चर्यात् पश्यति कश्चिदेनम् आश्चर्यवदते तथैव चानः आश्चर्यवश्चिनम् अन्यः शृणोति श्रुत्वापेनं वेद चैव कश्चित्। देहि नित्यम् अवोध्योऽयं देहि सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितं हर्हसि। स्वधर्मम् अपि चावेक्ष्य नाविकम्पितुं हर्हसि। धर्मादियुद्धश्रेयोऽन्यत् क्षत्रियस्य न विद्यते। यदृच्छाय चोपपन्नं स्वर्गद्वारम् अपावृतं सुखिन क्षत्रिया पार्थ लभन्ते युद्धम् ईदृशम्। अथ चेत्त्वम् इमं धर्मं संग्रमं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भवातस्य चाकीर्तिर्मरणा अतिरिच्यते। भयद्राणोदु उपरन्तं मम सन्ते त्वां महारथः एषं चात्वं बहुमतः भूत्वा यास्यसि लाघवम्। अवाच्य वादंश बहून् वदिष्यन्ति तवायितः
निन्दनातस्तव सामर्थ्यं ततो दुःखतरं नु किम्. हरे कृष्ण. Chitra Mataji will continue. Yes. Yes, Mataji, please unmute and start. Yeah. Hare Krishna. Hato va prapsyasi swargam jitva va bhukshyase mahim tasmaduttishta kaunteya yuddhaya krita nischayah sukha dukkhe same kritva labha labhau jaya jayau tato yuddhaya yujyasva नैवं पापम् अवाप्स्यसि एषा ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कामबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यावायो न विद्यते स्वल्पम् अप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाकह्यनन्तश्च बुद्धयो व्यवसायिनां याम् इमां पुष्पितां वाचं प्रवदन्त्यवपश्चितः वेदवादरथा पार्थ नान्यादस्तीति वादिनः कामात्मना स्वर्गपरा जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्य प्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्य विषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थः निर्योगक्षेम आत्मवान् यावान् अर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्तकर्मणि योगस्तः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्यो समो भूत्वा समत्वं योग उच्यते द्यूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धौ शरणं अन्विच्य कृपणा फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृत दुष्कृते तस्मात् योगाय युज्यस्व योगकर्मसु कौशलम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुति विप्रतिपन्ना ते यदा स्थास्यति निश्चल समाधावचला बुद्धिः तदा योगम् अवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किं प्रभाषेत किम् आसीत व्रजेत किम् श्री भगवान् उवाच प्रजहाति यदा कामान् सर्वान् पार्थमनुगतान् आत्मन्येवात्मना तुष्टः
स्थितप्रज्ञास्तदोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहः तत्तत् प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते छायं कूर्मो नाङ्गीव सर्वशः इन्द्रियानिन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसावर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्तासीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता दायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गा संजायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषविमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मविश्वास्यैर्विधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिपरयविष्टते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावा यथा शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावम् इवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियानिन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुने आपूर्यमानामचलप्रतिष्ठां समुद्रम् आप प्रविश्यांति यद्वत् तद्वत् कामायं प्रविश्यन्ति सर्वे स शान्तिम् आप्नोति न कामकामी विहया कामान्य सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति एषा भ्रामि स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यानां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः।
Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Ram, Hare Ram, Ram Ram, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Hare Krishna, Hare, Hare Hare, Hare Hare Rama, Hare Rama, Ram Ram, Hare Hare Hare, Hare, Hare Hare Rama, Hare, Hare Krishna Krishna, Hare Hare Krishna. Sneha Joshi, please unmute. Yes, Mataji. Hare Krishna. Om Shri Paramatmane Namaha. त्रयोदशोऽध्यायः कर्मयोग अर्जुन उवाच जायसी चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मान् नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भान् नैष्कर्म्य पुरुषोऽश्नुते न च सैन्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्म कृत् कार्यते ह्यवशः कर्म सर्वः प्रकृतिर्जैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस्य उच्यते यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोग मसक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्मजायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्धेद कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्व मेषवोस्त्विष्टकामधु देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परवाप्स्यथ इष्टान् भोगान् विवो देवा दास्यन्ते यज्ञभावितः तैर्दत्तान् प्रदायेभ्यो यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुज्यते ते त्वघं पापा ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्न संभवः यज्ञात् भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति यत्स्वात्मरतिरेव स्यादात्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो नाकृते नेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मात् सक्तः सततं
कार्यं कर्म समाचर असक्तो ह्याचरत् कर्म परमाप्नोति पुरुषः कर्मण्येव हि संसिद्धि मा स्थिता जनकादयः लोकसंग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो जनः यत् प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किश्चन नानावाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि ह्ययन्न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सिदेयुरिमे लोका न कुर्यान् कर्म चेदहं शङ्करस्य च कर्ता स्यामुपहन्यामिमाः प्रजाः सक्ताः कर्मण्यविद्वांसो यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा सक्ताश्चित् शुक्लोकसंग्रहं न बुद्धिभेदं जनयेत् ज्ञानां कर्मसंगिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढा सजन्ते गुणकर्मसु तान् सुकृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निमर्मो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्य मनुतिष्ठन्ति मानवः श्रद्धान्वन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वं ज्ञानविमूढास्तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्न वशमागच्छेत् तो ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मास्त्वनुतिष्ठतात् स्वधर्मे निधनश्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्नपि वाष्णेय बलादीव नियोजितः श्रीभगवानुवाच काम ऐष क्रोध ऐष रजो गुणसमुद्भवः महाशनो महापाप्मा विद्येनमिह वैरिणम् धूमेनाव्रियते वह्निर् यथा दर्शो मलेन च यथोब्लेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेणानप्लेन च इन्द्रियाणि मनोबुद्धिर्स्याधिष्ठानमुच्यते एतैर्विमोहयत्येष
ज्ञानमावृत्य देहिनं तस्मात् तत्त्वमिन्द्रियाणाद्यौ नियम्य भरतर्षभ पाप्मानं प्रजहीहेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेर्परतस्तु सः एवं बुद्धेर्परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोग नाम त्रयोदशोऽध्यायः। श्रीकृष्ण हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे हरे राम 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 हरे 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 कृष्ण हरे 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 कृष्ण हरे राम राम हरे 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 कृष्ण हरे कृष्ण राम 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 हरे हरे कृष्ण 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 हरे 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 राम हरे राम। यस नेत्रावती। हरे कृष्ण माताजी। हरे कृष्ण। अथ चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोग। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहम् अव्ययम् विवस्वान्मनः प्राह मनुरिक्ष्वाकवे ब्रवीत्। इवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले निह महता योगनष्ट परन्तप स एव्यं मयतीत्य योग प्रोक्त पुरातना भक्तोऽसेमि सखा चेति रहस्यं एतद् उत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथम् एतद् विजानीयाम् त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहुनि मे व्यतीतानि जन्मानि तव चार्जुन तान्याहं वेद सर्वाणि न त्वां वेद परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। पवित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति माम् एति सोऽर्जुन। वीतरागभयक्रोधः मन्मया मामुपाश्रिताः बहवो ज्ञानतपस्सा भूता मां मद्भवम् आगता। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्त कर्मणां सिद्धिं यजन्ते इह देवताः क्षिप्रं ये मानुषे लोके सिद्धिर्भवति कर्मजा। चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारम् अपि मां विद्याकर्तारम् अव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः
कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं किं कर्म किमकर्मेति कवयो पत्रमोहिताः तते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो यपि बोद्धव्यं च विकर्मणः अकर्मणस्य बोद्धव्यं गहना कर्मणो गतिः कर्मण्या कर्मणा यः पश्चेद् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्त कृष्ण कर्मकृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यापि प्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्त सर्वा परिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छलाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः संसिद्धौ असिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावतिष्ठचेतसः यज्ञायाचारत कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवं येवापरे यज्ञं योगिना प्रयुपास्यते ब्रह्माग्नौ वा परे यज्ञं यज्ञेनैयोपजुह्वति स्तोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वानीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्यज्ञानस्तपो यज्ञः योगयज्ञस्तथा परे स्वाध्यायज्ञश्च स्वाध्यायज्ञानयज्ञश्च यतया संसितावृताः आपने जुह्वति प्राणं परने पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायां परायणः अपरे नियताहारः प्राणन् प्राणेषु जुह्वति सर्वेऽपेति यज्ञविदः यज्ञाकस्पितकल्मषाः यज्ञशिष्टामृता भुजः यान्ति ब्रह्म सनातनं नायं लोकोऽस्त्ययज्ञस्य कुतोऽन्यः कुरु सत्तमा एवं बहुविधा यज्ञा वितता ब्राह्मणो मुखे कर्मजन विद्धि तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद् यज्ञात् ज्ञानयज्ञपरन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन प्रणिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्मन पुनर्मोहम् एवं यस्यसि पाण्डव तेन भूतान्यशेषानि द्रक्ष्यास्यात्मन्यातो मही अधिचेदसि पापेभ्य सर्वेभ्य पापकृत्
तमः सर्वज्ञानप्लवेनैव वृजिनां सन्तरिष्यसि यथैधांसि समिद्धोऽग्नि भस्मसात् कुरुतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मानि विन्दति श्रद्धवान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्धपरं शान्तिम् अचिरेणाधिगच्छति अज्ञश्च श्रद्धधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न प्राह न सुखं संशयात्मनः योगसन्न्यास्तकर्माणं ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृत्सं ज्ञानासीनात्मनः चित्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। Hare Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Hare Krishna, Krishna Krishna, Hare Hare, Hare Ram, Ram Ram, Hare Rama, Rama Rama, Hare Hare. Hare Hare. Yes, Hetal, please unmute. हरे कृष्ण माता जी। Hare Krishna. ओम नमो भगवते वासुदेवाय। अथ पंचमोऽध्याय कर्म संन्यास योग। अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च संससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवान् उवाच संन्यास कर्मयोगश्च निःश्रेयसकराम्बुभो तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। ज्ञेयस नित्यसंन्यासी यो न द्वेष्टि न काङ्क्षति निन्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। सांख्ययोगो पृथग्बाला प्रवदन्ति न पण्डितः एकं प्यास्थितः सम्यक् उभयो विन्दते फलम्। यत् सांख्ये प्राप्यते स्थानं तद् योगेरपि गम्यते। एकं सांख्यं च योगं च य पश्यति स पश्यति। संन्यासस्तु महाबाहो दुःखमाप्तुम् अयोगतः योगयुक्तो मुनिः ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्नन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह उन्मिषन् निमिषन् अपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्। ब्रह्मणाध्याय कर्माणि सङ्गमत्वक्ता करोति यः लिप्यते न स पापेन पद्मपत्रमयि वभास्यत। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गमः त्यक्त्वा आत्मशुद्धये। युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। युक्तः कामकारेण फले
चित्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्म फलं संयोगं स्वभावस्तु प्रवर्तते नादते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन म्रियन्ति च नव ज्ञानेन तु तद्ज्ञानं येषानाति स्मात्मनः तेषामादित्यज्ञानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मान सन्निष्ठास्तपरायणा गच्छत्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषा विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि सुनीचेव स्वपाके च पंडिताः समदर्शिनः इहेव तेर्जितः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः नः प्रहस्येत प्रियं प्राप्य नोद्विचेत् प्राप्य चाप्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद ब्रह्मणि स्थितः बाह्यस्पर्शे स्वसक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयमश्नुते ये हि संस्पर्शजा भोगा दुःखयो नय एव ते आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः शक्नोति हेवयः सोढु प्राक् शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स नु सुखी नरः योऽन्तः सुखान्तराराम तथान्त ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषय क्षीणकल्मषा छिन्नद्वैधायतात्मानः सर्वभूतहिते रता कामक्रोधवियुक्तात्मा यतीनायतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्या चक्षुश्चैवान्तरे भ्रुवो प्राणापानो समो कृत्वा नास्याभ्यन्तरचारिणो यतेन्द्रियं मनोबुद्धि मुनिर्मोक्षपरायण विगतेच्छा भयक्रोधो यः सदा मुक्त एव स भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदयं सर्वभूतानां ज्ञात्वा मा शान्तिमृच्छति ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः श्रीकृष्ण हरे कृष्ण हरे राम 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 हरे हरे कृष्ण हरे राम हरे राम राम हरे हरे 5, Dr. Nayan Joban Putra. Can you please raise your hand? I am not able to locate you. Are you there? Chapter 6. Sorry, chapter 6. Amrita Mataji, is she there? Nayana? No, Mataji, I cannot find her. I am here, but Nayana, you have to raise your hand. Raise your hand, and you have to rename your this one name with the chapter number.
She's telling I am here. I don't know from in message. Raise your hand. Hare Krishna. Nayana, can you please unmute? हाँ जी, हाँ जी, हाँ. मैं बोल सकती हूँ. वो मुझे उसका फंक्शन इतना नहीं आता. Okay. हाँ, मैं आपको बोलूँगी. चैप्टर 6 रिसाइट करने के लिए बोला था ना? हाँ जी, मैं तैयार हूँ. धर्मेश प्रभु जी ने आपको हाँ बताया. जी, मैं तैयार हूँ. मैं बोल सकती हूँ. हाँ. हरे कृष्ण. ठीक है. शुरू करूँ? हाँ. अथ षष्ठाध्यायः. श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुर्योगं तं वेत्ति पाण्डव न यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षो मुनैर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेतात्मनात्मानं नात्मानमवसादये आत्मैव यात्मनो बन्धुर् आत्मैव रिपुरात्मनः बन्धुरात्मात्मनः तस्य येनात्मैवात्मना जितः अनात्मानस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समालोष्टाश्मकाञ्चनः सुरन्मित्रायुदासीना मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशेष्यते योगी युञ्जित सततम् आत्मानं रहसि स्थितः एकाकी यतचित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं शैलाजीन कुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये समं काय शिरो ग्रीवं धारयन् अचलन् स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चितो युक्त आसीत मत्परः युजन्नेव सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यशनस्तस्तु योगोऽस्ति न चैकान्तमनतश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः
यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन् आत्मनि तुष्यति सुखमात्यन्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा च परं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्यात् दुःखसंयोग वियोगं योगसंज्ञितं स्वनिश्चयेन युक्तव्यो योगो निर्वण्यचेतसा संकल्प प्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेदत् बुद्धया धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्येतद् आत्मन्येव वशं नयेत् प्रशान्तमनसं येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि अचात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्ता साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वास्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि बलवद्दृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगो दुष्प्राप इति मे मतिः वश्यात्मना तु यतता Please unmute. You are muted. Hare Krishna. Hare Krishna. Yes. Continue. Okay. Arjun uvacha ayatihi shraddhayopeto yogacchalitamanasah अप्राप्य योग संसिद्धिं काम गति कृष्ण गच्छति
कच्चिन्नो भयविभ्रष्ट छिन्नाभ्रमेव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य चेत्ता न योपपद्यते। श्रीभगवानुवाच पार्थ नैवेह नामत्र विनाशस्तस्य विद्यते न हि कल्याणकृतश्चित् कश्चित् दुर्गतिं तात गच्छति प्राप्यं पुण्यकृतां लोकान् उषित्वा शाश्वते समः शुचीनां श्रीमतां गेहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्वि दुर्लभतरं लोके जन्म यदृदृशम् पवित्र जन तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धो कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धि किल्बिषः अनेक जन्म संसिद्ध स्ततो याति परां गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगीनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। इति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः सम्पूर्णम्। हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण राम हरे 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 कृष्ण हरे Yes, Karthik Prabhuji, Hare Krishna, you can unmute. Yes, Prabhuji, you can start. Hare Krishna. Hare Krishna. अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः श्रीभगवानुवाच मय्यासक्तमना पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यदा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं स विज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयो अन्यत् ज्ञातव्यम् अवशिष्यते मनुष्याणां सहस्रेषु कश्चित् यदति सिद्धये यतधामपि सिद्धानां कश्चिन्मां वेदि तत्त्वतः भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कारमिदीयं मे भिन्ना प्रकृतिरष्टता अपरेयमिदस्त्वन्यां प्रकृतिं वित्ति मे परां जीवभूतां महाबाहो ययेतं दार्तये जगत् एतद्योनीनि भूतानि सर्वाणीति उपादारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मद्दः परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोक्तं सूत्रे मणिगणा इव रजोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः के पौरुषं नृषु पुण्यो गन्धः पृथिव्यांश्च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु
बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम् बलं फलवतां चाहं कामरागविवर्जितं धर्मावृत्तो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विका भावा राजसास्तामशाश्च ये मत्त एव दितान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणमयेद्भावैरेपि सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम् दैवी ह्येषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेधां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः मायया अपहृतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा फल भजन्ते मां जना सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्तः एकभुक्तिर्विशिष्यते प्रियो हि ज्ञानिनो अत्यर्थम् अहं स च मम प्रियः उदाराः सर्व एवैते ज्ञानी तात्वैव मे मदम् आस्तितः स हि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान्यां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्ते अन्यदेवताः तं तं नियममास्ताय प्रकृत्या नियता स्वया यो यो यां यां धनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहं सदया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्धवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमाभन्नं मन्यन्ते माम् अबुद्धयः परं भावमजानन्दो ममाव्ययमनुत्तमं नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समधीतानि वर्तमानानि सार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छात्वेषसमुत्थेन त्वन्त्वमोहन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां द्वन्द्वकतं पापं ज्ञानां पुण्यकर्मणां जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यदन्ति ये ते ब्रह्म तद्विदुः कृत्स्न मध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानविज्ञान योगो नाम सप्तमोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम हरे राम राम हरे हरे राम राम हरे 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 कृष्ण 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 हरे वाघेला हरे राम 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 हरे हरे Heyur Wagela, please unmute and start. Hare Krishna Ma. Hare Krishna Ma, Dandavat Pranam. Am I audible? Yeah, Dandavat Pranam. Yes, you are audible. Thank you so much. Hare Krishna. Athastamo Adhyay. 8th chapter. Arjun Uvacha. Kim tad Brahma kim adhyatmam kim karma purushottama adhibhutam adhibhutam cha kim proktam adhidevam kim uchyate.
अधियज्ञः कथं पुत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्री भगवान उवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भव करो विसर्ग कर्म संज्ञितः। अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् आदियज्ञोऽहमेवात्र देहे देहभृतां अंतकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः। यं यं वापि स्मरन् भावं त्यजन्त्यन्ते कलेवरं तं तमेव इति कौन्तेय सदा तद्भावभावः। तस्मात् सर्वेषु कालेषु मामनुस्मर युध्य च मयि अर्पिता मनो बुद्धिर्मामे वैश्यस्य संशयः। अभ्यासयोगेन इतसानां पुरुष मनोरणीय समनुस्मरेद्यः सर्वस्य धारा रमचिन्त्य रूप मादित्य वर्ण तमसः परस्तात्। Hare Krishna, there is a disturbance. You can off your video. You have network issue, I think. Please off your video. Please off your video. Yeah, see, I think you have network issue. Please off your video so that audio can be clear and you can continue. Hare Krishna. Okay. Should I off my mic? Yeah, if you off, should I off my video? Yeah, that may help to improve. Am I audible? Yes. Should I off my video or should I keep it on? You can off. Already it's off, right? You can continue. Dandavat pranam. Should I on my video or? You can continue reciting. Should I on it? Okay. You can continue. Yadaksharam Veda Vido Vadanti Vishanti Brahmacharya Charanti Tate Padam Sangrahan Pravakshye Patani Manuriddhi Yatman Mayumaran Om Ekakshara Brahma Vyam Smaran. Sorry, you have a connection problem, I think. We are not able to hear you properly. You have connection problem. Yes, anyone would like to recite? Continue. Yes, if anyone. Yes, Rajeshwari. Just message me if anyone would like to recite. Hare Krishna, Dandavat pranam. Am I audible? No, you're not audible. Some problem is there. Hare Krishna, Dandavat pranam. Am I now audible? You're audible, but while reciting shloka, it's your voice is breaking. We are not at all. You're not able to follow you. That's a problem. Hare Krishna. Hare Krishna, Dandavat pranam. Am I now audible? You can try, but if it is not audible, I'll just mute you and I'll give someone else. Okay, you can just try now. Okay. Mamupetya punarjanma dukhalayam shashvatam napnuvanti mahatmana samsiddhim paramam gata abrahma bhuvanna loka punaravartino arjuna mamupetya tu kaunteya punarjanma na vidyate.
सहस्रयुग पर्यंत महर्यद् ब्रह्मणो विदु रात्रिं युग सहस्रांता तेहो रात्र विदो जना भूतग्राम स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यहरागमे परस्तस्मास्तु भावोऽन्यो व्यक्तो व्यक्ता सनातन You left one shloka. You left one यः shloka. स सर्वेषु भूतेषु नश्यत्सु न विनश्यति. Please don't leave any shlokas. You left the 18th shloka. Avyakta vyaktayah sarvaha. अव्यक्ताद्वयक्त सर्वा प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्राम स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यहरगमे. परस्तस्मास्तु भावो यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति. अव्यक्तोऽक्षर इत्युक्तमाहुः परां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम. पुरुषः सपरः पार्थ भक्त्या लभ्यस्त्वनन्यना यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ. अग्निर्ज्योतिरः शुक्ल षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जना. धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते. शुक्लकृष्णे गतिहेते जगतः शाश्वते मते एकया यात्यनावृत्ति मन्यया वर्तते पुनः नैते श्रुति पार्थ ज्ञान योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन. हरे कृष्णा वेदेषु यज्ञेषु तपस्सु चैव दानेषु पुण्यं प्रशंसति तत्सर्वमिदं विदित्वा योगी परम स्थानमुपैति चाद्यं. हरे कृष्णा कृष्ण कृष्ण हरे हरे. ओम तत्सत इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर ब्रह्म योगो नाम अष्टमोऽध्यायः. हरे कृष्ण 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 हरे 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 राम राम हरे राम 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 हरे हरे कृष्ण हरे कृष्ण हरे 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 राम राम हरे राम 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 हरे कृष्ण कृष्ण. हरे कृष्ण. Yes, Rakshita, please unmute. Hare Krishna, Rakshita, please unmute. Again muted. Am I audible now? Yes, you can start. अथ नवमोऽध्यायः. श्रीभगवानुवाच इदं तु गुह्यतमं प्रवक्ष्यामि. Sorry, one moment. Hare Krishna. I have to give to someone else if you take more time. Please unmute and start. Yes, I am unmuting you. Please unmute.
श्रीभगवानुवाच इदं तु गुह्यतमं प्रवक्ष्यामि अनुसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे अशुभात् राजविद्या राजगुह्यं पवित्रम् इदमुत्तमं प्रत्यक्ष्या वगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धादानया पुरुषा धर्मस्यास्य परन्तपा अप्राप्या मां निर्वर्तन्ते मृत्युसंसारवर्त्मनि मया ततम् इदं सर्वम्. Can you chant a bit faster? Don't give gap, and also bit louder, please. मया ततम् इदं सर्वं जगद् अव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं ते स्व अवस्थिता. Hare Krishna. Please don't give gap in between. Continuous. You have to chant continuously. Yes, I think I should give to someone else. Is there any Hare Krishna? Is there any connection problem? Network problem? Connection problem. See, you are using two mobiles. Please disconnect one mobile. Hare Krishna. You can disconnect from one mobile. Don't connect with two mobiles. Hare Krishna. Can you please unmute? Hare Krishna Mataji. Please continue. Don't waste time, please. Yes. Maya thatam idam sarvam jagad avyaktamurtina matstani sarvabhutani nachaham teshva avastita nacha matstani bhutani pashyame yogamaishwaram bhutabranna cha bhutasto mamatma bhuta bhavana यथाकाशः स्थितो नित्यं वायु सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीति उपधारया सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिं स्वाम् अवस्थाभ्या विसृजामि पुनः पुनः भूतग्रामम् इमं कृत्स्नम् अवाशं प्रकृतेर्वशात् न च मां तानि कर्माणि निबध्नन्ति धनञ्जया उदासीनवद् आसीनम् असक्तं तेषु कर्मसु मायाध्यक्षेण प्रकृतिर्सूयते सा चराचरं हेतुनानेन कौन्तेय जगद् विपरिवर्तते अवज्ञानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावम् अजानन्तो मां भूता महेश्वरम् मोघाशा मोघकर्माणो मोघज्ञाना विचेतसा राक्षसीम् आसुरीं चैव प्रकृतिं मोहिनीम् आश्रिता महात्मानास्तु मां पार्था दैवीं प्रकृतिमाश्रिता भाजन्ते अनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्ताश्च दृढव्रता नमस्यस्ताश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चापि अन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञ स्वदाहम् अहम् औषधम् मंत्रो अहम् एवाज्ञम् अहम् अग्निरहं हुतम् पिताहम् अस्य जगतो माता धाता पितामहा वेद्यं पवित्रम् ओंकार ऋक्साम यजुरेव च गतिर्भर्ता प्रभु साक्षी निवासा सरनां सुहृत् प्रभावा प्रलयास्तानं निधानं बीजमव्ययम्
तपामि अहं वर्षं निघ्रणामि उत्सृजामि च अमृतं चैव मृत्युश्च सद् असच्चाहम् अर्जुन त्रैविद्यमां सोमपापो तपाप यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देव भोगान् तें तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मार्त्यलोकं विशन्ति एवं त्रयीधर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् ये अपि अन्यदेवता भक्ता यजन्तो अश्रद्धयान्विता ते अपि माम् एव कौन्तेय यज्ञन्ति अविडपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु माम् अभिजानन्ति तत्त्वेन तच्च्यवन्ति ते यान्ति देवव्रता देवां पितॄन् यान्ति पितृव्रता भूतानि यान्ति भूतेज्या यान्ति मद्याजिनो अपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छते तद् अहं भक्ति उपहर्तम् अश्नामि प्रयतत्मना यत् करोषि यद् अश्नासि यज्जुहोसि ददासि यत् तपस्यासि कौन्तेय तत् कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो माम् उपश्यसि समो अहं सर्वभूतेषु न मे द्वेषु अस्ति न प्रिया ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदराचारो भजते माम् अनन्यभाक् साधुरेव समन्तव्या सम्यक् व्यवस्थितो हि सा क्षिप्रं भवति धर्मात्मा शश्वत् शान्तिं निगच्छति कौन्तेय प्रतिजानीह न मे भक्त्या प्रणश्यति मां हि पार्था व्यपाश्रित्य ये अपि स्युः पापयोनया स्त्रियो वैश्यास्तथा शूद्रास्ते अपि यान्ति परां गतिम् किं पुनर्ब्राह्मणा पुण्या भक्ता राजर्षयस्तथा अनित्यम् असुखं लोकम् इमं प्राप्य भजस्व माम् मन्मना भावमद्भक्तो मद्यागी मां नमस्कुरु माम् एवैष्यासि युक्त्वैवम् आत्मानं मम मत्परायणा इति ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्यो योगो नाम नवमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण कृष्ण हरे कृष्णा कृष्णा हरे राम कृष्णा कृष्ण Yes, Kumuda Saptarshi, please unmute. Hare Krishna Mataji, then with Pranam. Please start. Atha dashamam dhyayaha Shri Bhagavan uvacha Bhuya eva mahabaho Shrunu me paramam vachaha Yatteham priyamanaya Vachyami hitakamyaya Ame vidusarganaha Prabhavam namaharshaya Aham adirhi devanam Maharshinaam cha sarvashah Yo mam jamanadim cha Vitti loka maheshwaram Asamudha samartyeshu Sarva papai pramuchyate बुद्धिर्ज्ञानम् असम्मोहः क्षमा सत्यं दमः शमः
सुख दुःखं भवो भावः भयं चाभयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावभूतानां मत्त एव पृथग्विधः महर्षया सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषां लोक इमा प्रजाः एता विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकल्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत् सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भाव समन्वितः मच्चित्ता मद्गता प्राणः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं पश्यन्ति च रमन्ति च येषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन मामुपयान्ति ते येषाम् एवानुकम्पार्थम् अहम् अज्ञानजं तमः नाशयात्म्यात्मभावस्थः ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वं एतद्रुतं मन्ये यन्मावदसि केशव न हि ते भगवनं व्यक्तिं विदुर्देवान् दानवः स्वयं एवात्मनात्मानं विद्धत्वं पुरुषोत्तम भूतभावान् भूतेश देवदेव जगत्पते वक्तुम् अर्हस्य शेषेण दिव्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां स्वं व्यापतिष्ठसि कथं विद्यामहं योगिन् स्वान् सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूया कथय तृप्तिर्हिं शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यता कुरु श्रेष्ठः नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयः स्थितः अहम् आदिश्च मध्यं च भूतानामन्तमेव च आदित्यानामहं विष्णुः ज्योतिषां रवि अंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणाम् अहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणाम् अहम् पुरोदसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्म्येकमक्षरम् यज्ञानां जपयज्ञोऽस्मि
स्थावराणां हिमालयः अश्वत्थं सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवासमश्वानां विद्धि मामृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानाम् अहं वज्रं धेनूनामस्मि कामधुक् प्रजनाश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसाम् अहं पितॄणां चास्मि यमसंयमतम् अहं प्रह्लाद चास्मि दैत्यानां कालकलयताम् अहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनां पवतामस्मि रामर्षस्त्रभृताम् अहं दशानां मकरं चास्मि स्रोतसामस्मि जाह्नवी सर्गाणां मादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मा विद्या विद्यानां वादप्रवदताम् अहम् अक्षराणामकारोऽस्मि द्वन्द्वसामसिकस्य च अहमेवाक्षयकालः दाताहं विश्वतोमुखः मृत्यु सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्ति श्रीवाक्च नारीणां स्मृतिर्मेधा धृति क्षमा बृहत्सामा तथा साम्ना गायत्री छन्दसाम् अहम् मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरम् द्यूतं छलयतामस्मि तेजस्विनाम् अहम् जयोऽस्मि व्यवसायोऽस्मि सत्वं सत्त्ववताम् अहम् वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनामप्यहं व्यासः कवीनाम् उशना कविः दण्डो दमयताम् अस्मि नीतिरस्मि जिगीषताम् मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवताम् अहम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत् स्यान् मया भूतं चराचरम् अन्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तुद्देश प्रोक्तः विभूतेर्विस्तरो मया यद्यद् विभूतिमत्सत्त्वं श्रीमद्दुर्जितमेव वा तत्तद्देवावगच्छत्वं मम तेजोष संभवम् अथवा बहुनैतेन किं ज्ञातेन तवर्जुन विष्टव्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषदसु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूतियोगो नाम दशमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण माता जी। Sumana Nayak, please unmute. हरे कृष्ण। हरे राम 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 हरे हरे। अथ एकादशोऽध्यायः। हरे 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 हरे। अर्जुन उवाच मदनुग्रहाय परमं
गुह्यम् अध्यात्मसञ्जितं यत्त्वयोक्तं वचस्थेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्थ कमलपत्राक्ष महात्म्यामपि चाव्ययम् एवमेतद्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वर्यं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्तं जगत्कृष्णं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्ष्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यथायुधम् दिव्यमालाम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्तं जगत्कृष्णं प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा तथ स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपम् नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप किरीटिनं गदीनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्य समन्तात् दीप्तानलार्काद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानम् त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे। हरे कृष्ण माता जी। Am I audible? हरे कृष्ण माता जी। Am I audible? Mataji, continue. You are audible. त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं तमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयेकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन्
अमीहि त्वां सुरसङ्घा विशन्ति केचिद्भीताः प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्या विश्वेश्विनौ मरुतश्चोष्मपाश्च गन्धर्वयक्षासुर सिद्धसङ्घा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्र नेत्रं महाबाहो बहुबाहुरुपादं बहूदरं बहुदंष्ट्राकरालं दृष्ट्वा लोकाः प्रव्यथितास्तताहं नभस्पृशं दीप्तमनेकवर्णं व्यातातनं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो दंष्ट्राकरालानि च ते मुखानि दंष्ट्रैव कालानलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैवाव निपालसङ्घे भीष्मो द्रोणसूतपुत्रस्तथासौ सहास्मदीयैरपि योधमुखैः वक्त्राणि ते त्वरमाणा विशन्ति दंष्ट्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतंगा विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलीहसेग्र समान समन्तात् लोकान् समग्रान् वदनैर्ज्वलब्धिः तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्रा प्रतपन्ति विष्णो. Hare Krishna. Next, ಬೇರೆಯವರಲ್ವಾ? Padma, please raise your hand. I'm not able to locate you. Please raise your hand, Padma. Hare Krishna. ಮಾತಾಡೋದು ಹಾ ನೀವಮ್ಮ ಓದ್ಲಿಕ್ಕೆ 11ನೇ ಅಧ್ಯಾಯ ಕೇಳಿಸ್ತಾ ಇದೆಯಾ? ಹಾ ಕೇಳಿಸ್ತಾ ಇದೆ. ನಿಮ್ಗೆ ಹ್ಯಾಂಡ್ ರೈಸ್ ಮಾಡ್ಲಿಕ್ಕೆ ಹೇಳಿದ್ದಲ್ವಾ? ಮಾಡಿದ್ದೆ ಮೇಡಮ್. ಸರಿ. ಹಾ ಹರೇ ಕೃಷ್ಣ ಮಾತಾಜಿ. ಆಖ್ಯಾಹಿ ಮೇ ಕೋ ಭವಾನುಗ್ರ ರೂಪೋ ನಮೋಸ್ತು ತೇ ದೇವವರ ಪ್ರಸೀದ ವಿಜ್ಞಾತುಮಿಚ್ಛಾಮಿ ಭವಂತಮಾದ್ಯಂ नहि प्रजानामि तव प्रवृत्तिं. श्री भगवानुवाच कालोऽस्मिन् लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः. तस्मात् समुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धं. मय्येवैते निहतां पूर्वमेव निमित्तमात्रं भव सव्यसाचिन्. द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यानपि योधवीरान् मया तास्त्वजहिमावृतिष्ठ यद्यस्वचेतासि रणे सपत्नान्. संजय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपामानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गतं भीतः प्रणम्य. अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च
रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः कस्माच्च तेन न मेरन् महात्मन् गरीयसे ब्रह्मणोऽप्याधिकर्ते अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप वायुर्यमोर्ग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्व नमो नमस्तेस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादत पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोति ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चावहासार्थमसक्तोऽस्ति विहारशय्यासनभोजनेषु एकोऽथवाप्यच्युत तत्समक्षं तत्क्षामये त्वामम् अहमे प्रमेयं पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समोऽस्त्यभ्यग्रह कुर्तोऽन्यो लोकत्रये अप्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहीमीशमीढ्यं पितेव पृतस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देव रूपं प्रसीद देवेश जगन्निवास किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितम् आत्मयोगात् तेजोमयं विश्वम् अनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वं न वेदयज्ञाद्यर्नेन ध्यानैः न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपं शक्य अहं नैलोके दृष्टुं त्वदन्येन कुरु प्रवीरा मा ते वृता मा च विमूढभावो दृष्ट्वा रूपं घोरमीदन्यमेदं वृपेतभिः प्रीतमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य। सञ्जय उवाच इत्यर्जुनं वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा दृश्वेदः मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिस्ततः। श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्ट्वानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेज्यसा शक्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्वया शक्यः अहमेवं विदोऽर्जुना ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृन्मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डव। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपसन्दर्शनयोगो नाम एकादशोऽध्यायः।
Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Krishna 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 Hare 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 Ram Rama, Ram Hare Ram Hare, Ram Krishna Ram Rama, Hare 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 Ram, Hare Hare, Ram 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 Hare Ram. Yes. Hare Krishna, Ayush, you can unmute. Yes, ma'am. Hare Krishna Mataji. Om Shri Paramatmane Namaha. Shrimad Bhagavad Gita Atha Dvadashodhyayah. Arjuna Uvacha Evam Satatayuttaye Bhatta Swam Paryupasate Ye Chapyaksharam Avyaktan Teshan Yodavittamaha. Shri Bhagavanuvach Mayyaveshya mano ye man nityayutta upasate shraddhaya parayopetas te me yuttatamamataah ye tvaksharamanirdesyam avyuttam cha paryupasate sarvatra namachintyan cha tutasthamachalañ dhruvam sanniyam yendriyagramam सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वन्न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यथः सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धानामत्
परमा भक्तास्तेऽतीव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोगो नाम द्वादशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। हरे हरे कृष्ण हरे कृष्ण हरे हरे कृष्ण कृष्ण हरे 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 राम कृष्ण राम राम हरे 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 कृष्ण कृष्ण हरे राम हरे हरे राम राम हरे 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 कृष्ण हरे कृष्ण हरे हरे राम हरे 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 राम हरे राम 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 हरे हरे राम राम Kanchan, please unmute. Kanchan, Hare Krishna. Hare Krishna, Mataji. Yes. Hare Krishna. Hare Krishna. दंडवत प्रणाम शिक्षा गुरु गौरी श्याम दास। दंडवत प्रणाम शोभा माता जी। दंडवत प्रणाम सभी भक्तों को। ओम श्री परमात्मे नमः। चैप्टर 13, नेचर द एंजॉयर एंड द कॉन्शियसनेस। इति त्रयोदशोऽध्यायं प्रस्तुतम्। अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदुमिच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्तत् ज्ञानं मतं मम। तत्क्षेत्र यच्च जादुक्च यदिकारीर्यतश्च यत् सचयो यत्प्रभावश्च तस्मात् सेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चते। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पश्चेन्द्रियगोचरः। इच्छा द्वेषः सुखं दुःखं सञ्जातश्चेतनाकृति एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। अमानित्वमदम्भित्वम् अहिंसा क्षातिरार्जवम् आचार्योपासनं शौचं स्थैर्यम् आत्मं विनिग्रहः। इन्द्रियार्थार्थेषु वैराग्यम् अहङ्कारम् एव च जन्म मृत्यु जरा व्याधि दुःखदोषनुदर्शनम् असक्तिरनभिष्वङ्ग पुत्रदार गृहादिषु नित्यं च समति चित्तत्वमिष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्व मरर्तिर्जन संसदि अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतत् ज्ञानमिति प्रोक्तं ज्ञानं यदत्तो अन्यथा। ज्ञेयं यत्त प्रवक्ष्यामि यज्ञात्वा अमृतेषु ते अनादिमत्परं ब्रह्मन् सत्तनासत अदुच्यते। सर्वतः पाणिपादं तत्सर्वतो शिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभ्रूश्चैव निर्गुणं गुणभोक्तृ च बहिरतंश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तद्विज्ञेयं दूरस्थं चान्तिके च तत् अविक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योति तमसो परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विशिष्टतम्
इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्तम् एतद्विज्ञाय मद्भवायोपपद्यते प्रकृतिं पुरुषं चैव विद्यानादि उभावपि विकारांश गुणाश्चैव विद्धि प्रकृतिसम्भवान् कार्यकारेण कर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणात् कारणं गुणसत्यो संगोऽस्य सद् असद्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेनि चाप्युक्तो देहेऽस्मिन् पुरुषं परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तनोऽपि न स भूयोऽभिजायते ज्ञानेनान्मनि पश्यन्ति केचिदान्मानमान्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वा नेभ्य उपासते तेऽपि चातीतरन्येव मृत्युं श्रुतिपरायणः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रं संयोगत तद्विधि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वर विनश्यन् स्वन्ति विनश्यन्तं यः पश्यति स पश्यति प्रकृति समं पश्यन्नि सर्वत्र समवस्थिन् ईश्वरं न हिंस्त्यात्मनात्मानं ततो याति परागतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारः पश्यति यदा भूतपृथक् भाव अनेकस्थमनुपश्यति तत एवं च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वा निर्गुणत्वात् परमात्मानय अव्ययं शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्य आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे यथात्मानोऽप्यलिप्यते यथा प्रकाश प्रत्येकं कृष्णं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रं क्षेत्रज्ञयोरेव अन्तर्ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् सर्वोपनिषदो गावो दोग्धा गोपालनन्दनं पार्थो वत्साह सुधीरभोक्ता दुग्धं गीत हरे कृष्णा कृष्ण कृष्ण हरे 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 कृष्ण हरे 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 राम राम हरे हरे राम हरे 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 कृष्ण हरे हरे राम हरे हरे कृष्ण हरे राम कृष्ण राम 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 हरे कृष्ण नमिता हरे कृष्ण हरे कृष्ण हरे कृष्ण अथ चतुर्दशोऽध्यायः गुणत्रय विभाग योगः श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलयेन वदन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददात्यमं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः
तासां ब्रह्म महोद्योनिः अहं बीजप्रदः पिता सत्वं रजस्तमिति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्तज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमः स्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृत्ति तु प्रलयं याति देहभृत् तदोत्तं विदां लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गीषु जायते तथा प्रलीनस्तमपि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ताः मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्ताः अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रिन् देहि देह समुद्भवान् जन्म मृत्यु जरा दुःखै विमुक्तोर्मतमश्नुतै अर्जुन उवाच कैर्लिङ्गे स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणानतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गतै समदुःख सुख स्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भ परित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे गुणत्रय विभागयोगो नाम चतुर्दशोऽध्यायः
हरे कृष्णा हरे हरे कृष्णा हरे हरे कृष्णा कृष्ण हरे हरे राम हरे राम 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 हरे हरे Hare Krishna, Krishna Krishna, Hare Hare Hare, Hare Rama, Rama Rama, हरे Hare राम Hare. राम Yes, Lajita, please unmute. हरे कृष्ण हरे कृष्ण। अथ पंचमोऽध्यायः पुरुषोत्तमयोगः श्रीभगवानुवाच ऊर्ध्वमूलं हदाशाकम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि येषं वेद स वेदवेत् अधश्चोत्वं प्रस्तुता तस्य शाकं गुणा प्रवृत्ता विषयप्रवाला आदर्शमूला अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तदोपलभ्यते नान्तो न चादि च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततं पदं तत्परिमार्गितव्यम् यस्मिन् गता निवृत्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्ति प्रस्तुता पुराणी निर्माणमोहाजितसङ्गदोषम् आध्यात्मनित्या विनिवृत्तकामः द्वन्द्वे विमुक्तः सुखदुःखसञ्जये गच्छन्तमूढा पदमव्ययं तत् न तद्भासयते सूर्य न शशाङ्को न पावकः यद्गत्वा न निवृत्तन्ते तद्धामा परमं मम ममैवांशो जीव ಹರೇ ಕೃಷ್ಣ ಲಜಿತಾ ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ, ಮ್ಯೂಟ್ ಆಗಿದ್ದೀರಿ. ಲಜಿತಾ ಅವರೇ ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ. ಹರೇ ಕೃಷ್ಣ ಲಜಿತಾ. ಹರೇ ಕೃಷ್ಣ ಲಜಿತಾ ಅವರೇ ಕೇಳ್ತಾ ಇದೆಯಾ? ಹರೇ ಕೃಷ್ಣ ಲಜಿತಾ ಅವರೇ ಅನ್ಮ್ಯೂಟ್ ಮಾಡಿ. ಸೇವತೆ उत्क्रामन्तं स्थितं व्याप्ति भुञ्जानं वा गुणान्वितं विमूढनानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तयोगिनश्चैनं पश्यन्तात्मनवस्थितं यतन्तो यापृतात्मानो नैनं पश्यन्त चेतसः यदादित्यागतं तेजो जगद्भासयतेऽखिलम् यच्चन्द्रामसि यच्चाग्नो तत्तेजो विधिमामकम् गामाविश्य च भूतानि धारायाम्यहमोजसः उष्णमीहौषधी सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वनरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानासमायुक्तः पाचाम्युम्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्फुतिज्ञानमापोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् त्वामिमो पुरुषो लोके क्षरश्चाक्षर एव च क्षर सर्वाणि भूतानि कोटस्थक्षर उच्यते उत्तमः पुरुषस्तन्या परमात्महुदाहुतः यो लोकत्रयमाविश्य बिभत्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतिथा पुरुषोत्तमः यो मामेवम् असम्मूढो जानाति पुरुषोत्तमम् स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदामुक्तं मया नघ एतत् बुद्ध्वा बुद्धिमान् सत् कृतकृतश्च भारत ओम तत्सति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां
योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तम योग प्राप्ति योगः पंचमोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे हरे कृष्ण कृष्ण हरे हरे कृष्ण राम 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 हरे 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 कृष्ण हरे हरे राम हरे राम राम हरे राम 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 हरे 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 कृष्ण हरे हरे राम Yes, B. Rajamma, please unmute ಮಾಡಿ. ಹರೇ ಕೃಷ್ಣ ಮಾತಾಜಿ. ಹರೇ ಕೃಷ್ಣ, ಸ್ಟಾರ್ಟ್ ಮಾಡಿ. ಕೇಳಿಸ್ ಅತ ಷೋಡಶೋಧ್ಯಾಯಃ ದೈವಾಸುರ ಸಂಪದ ವಿಭಾಗ ಯೋಗಃ. ಶ್ರೀ ಭಗವಾನುವಾಚ ಅಭಯಂ ಸತ್ವ ಸಂಶುದ್ಧಿಃ ಜ್ಞಾನ ಯೋಗ ವ್ಯವಸ್ಥಿತಿಃ ದಾನಂ ದಮಶ್ಚ ಯಜ್ಞಶ್ಚ ಸ್ವಾಧ್ಯಾಯಸ್ತಪಹಾರ್ಜವಂ ಅಹಿಂಸಾ ಸತ್ಯಮಾಕ್ರೋಧಃ ತ್ಯಾಗಃ ಶಾಂತಿರಪೈಶುನಂ ದಯಾ ಭೂತೇಶ್ವಲೋಲುತ್ವಂ ಮಾರ್ದವಂ ಹೀರಚಾಪಲಂ ತೇಜಃ ಕ್ಷಮಾ ಧೃತಿಃ ಶೌಚಂ ಆದ್ರೋಹೋ ನಾತಿಮಾನಿತಾ ಭವಂತಿ ಸಂಪದಂ ದೈವೀಂ ಅಭಿಜಾತಸ್ಯ ಭಾರತ ಡಂಭೋ ದರ್ಪೋ ಹತಿಮಾನಶ್ಚ ಕ್ರೋಧಃ ಪಾರುಷ್ಯಮೇವ ಚ ಅಜ್ಞಾನಂ ಚಾಪಿ ಜಾತಸ್ಯ ಪಾರ್ಥ ಸಂಪದಮಾಸುರೀಂ ದೈವೀಂ ಸಂಪದ್ ವಿಮೋಕ್ಷಾಯ ನಿಬಂಧಾಯ ಸುರಿಮತಾ ಮಾ ಶುಚಃ ಸಂಪದಂ ದೈವೀಂ ಅಭಿಜಾತೋಸಿ ಪಾಂಡವ ದ್ವೌ ಭೂತಸರ್ಗೌ ಲೋಕೇಸ್ಮಿನ್ ದೈವಃ ಸುರ ಏವ ಚ ದೈವೋ ವಿಸ್ತರಶಃ ಪ್ರೋಕ್ತಮಃ ಆಸುರಂ ಪಾರ್ಥ ಮೇ ಶೃಣು ಪ್ರವೃತ್ತಿಂ ಚ ನಿವೃತ್ತಿಂ ಚ ಜನಾನ ವಿದುರಾಸುರಃ ನ ಶೌಚಂ ನಾಪಿ ಚಾಚಾರೋ ನ ಸತ್ಯಂ ತೇಷು ವಿದ್ಯತೆ ಅಸತ್ಯಮ ಪ್ರತಿಷ್ಠಂತೆ ಜಗದಾಹುರನೀಶ್ವರಂ ಅಪರಸ್ಪರ ಸಂಭೂತಂ ಕಿಮನ್ಯತ್ ಕಾಮಹೈತುಕಂ ಏತಾಂ ದೃಷ್ಟಿಮವಷ್ಟಭ್ಯ ನಷ್ಟಾತ್ಮಲೋಲ್ಪ ಬುದ್ಧಯಃ ಪ್ರಭವಂತ್ಯುಗ್ರ ಕರ್ಮಾಣಃ ಕ್ಷಯಾಯ ಜಗತೋ ಹಿತಃ ಕಾಮಮಾಶ್ರಿತ್ಯ ದುಷ್ಪೂರಹಂ ಡಂಬಮಾನಮದಾನ್ವಿತಃ ಮೋಹಾದ್ ಗೃಹೀತ್ವ ಸದ್ಗ್ರಾಹಾನ್ ಪ್ರವೃತಂತೆ ಶುಚಿವ್ರತಃ ಚಿಂತಾಮಪರಿಮೇಯಾಂ ಚ ಪ್ರಳಯಾಂತಮುಪಾಶ್ರಿತಃ ಕಾಮೋಪಭೋಗ ಪರಮ ಏತಾವದಿತಿ ನಿಶ್ಚಿತಃ ಆಶಾಪಾಶತೈರ್ಬದ್ಧಾಃ ಕಾಮಕ್ರೋಧಪರಾಯಣಃ ಈಹಂತೆ ಕಾಮಭೋಗಾರ್ಥಂ ಅನ್ಯಾಯೇನಾರ್ಥ ಸಂಚಯಾನ್ ಇದಮದ್ಯ ಮಯಾ ಲಬ್ಧಂ ಇಮಂ ಪ್ರಾಪ್ಸೆ ಮನೋರಥಂ ಇದಮಸ್ತಿ ಇದಮಪಿ ಮೇ ಭವಿಷ್ಯತಿ ಪುನರ್ಧನಂ ಅಸೌ ಮಯಾ ಹತಂ ಶತ್ರುಃ ಅನಿಶ್ಯೇ ಚಾಪರಾನಪಿ ಈಶ್ವರೋಹಮಹಂ ಭೋಗಿ ಸಿದ್ಧೋಹಂ ಬಲವಾನ್ ಸುಖಿ ಆಡ್ಯೋಬಿ ಜನವಾನಸ್ಮಿ ಕೋನ್ಯೋಸ್ತಿ ಸದೃಶೋ ಮಯಾ ಯಕ್ಷೇ ದಾಸ್ಯಾಮಿ ಮೋದಿಷ್ಯ ಇತ್ಯಜ್ಞಾನ ವಿಮೋಹಿತಾಃ ಅನೇಕ ಚಿತ್ತ ವಿಭ್ರಾಂತಾಃ ಮೋಹಜಾಲ ಸಮಾವೃತಾಃ ಪ್ರಸಕ್ತಾಃ ಕಾಮಭೋಗೇಷು ಪತಂತಿ ನರಕೇಷು ಚ ಆತ್ಮಸಂಭಾವಿತಾಃ ಸ್ತಬ್ಧಾಃ ಧನಮಾನಮದಾನ್ವಿತಾಃ ಯಜಂತೆ ನಾಮ ಯಜ್ಞೈಸ್ತೆ ಡಂಬೇನ ವಿಧಿಪೂರ್ವಕಂ ಅಹಂಕಾರಂ ಬಲಂ ದರ್ಪಂ ಕಾಮಂ ಕ್ರೋಧಂ ಚ ಸಂಶ್ರಿತಾಃ ಮಾಮಾತ್ಮ ಪರದೇಹೇಷು ಪ್ರದ್ವಿಂಶಂತೋಭ್ಯಸೂಯಕಾಃ ತಾನಾಹಂ ದ್ವಿಷತಃ ಕ್ರೂರಾನ್ ಸಂಸಾರೇಷು ನರಾಧಮಾನ್ ಕ್ಷಿಪಾಮ್ಯಜಶ್ರಮಶುಭಾನ್ ಅಸುರೇಶ್ವ ಯೋನಿಷು ಆಸುರಿಂ ಯೋನಿಮಾಪನ್ನಾಃ ಮೂಢಾ ಜನ್ಮನಿ ಜನ್ಮನಿ ಮಾಮ ಪ್ರಾಪ್ಯೈವ ಕೌಂತೇಯ ತತೋ ಯಾಂತ್ಯಧಮಾಂ ಗತಿಂ ತ್ರಿವಿಧಂ ನರಕಸ್ಯೇದಂ ದ್ವಾರಂ ನಾಶನಮಾತ್ಮನಃ ಕಾಮಃ ಕ್ರೋಧಸ್ತಥಾ ಲೋಭಃ ತಸ್ಮಾದೇತತ್ರಯಂ ತ್ಯಜೇತ್ ಏತೈರ್ವಿಮುಕ್ತಃ ಕೌಂತೇಯ ತಮೋದ್ವಾರೈಸ್ತಿರ್ಭಿನರಃ ಆಚರತ್ಯಾತ್ಮನಃ ಶ್ರೇಯಃ
ततो याति परां गतिं या शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितो ज्ञात्वा शास्त्रविदोनोक्तं कर्म कर्तुमिहार्हसि। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर संपद्विभागयोगो नाम षोडशोऽध्यायः। हरे कृष्णा हरे हरे कृष्ण कृष्ण हरे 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 राम हरे राम हरे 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 कृष्ण कृष्ण हरे राम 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 हरे हरे कृष्ण कृष्ण हरे हरे राम राम हरे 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 कृष्ण हरे हरे राम राम हरे हरे कृष्ण कृष्ण। Yes, Krishna Vene, please unmute. Start. ॐ श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः श्रद्धात्रय विभागयोगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषु निष्ठा तु का सत्त्वं रजस्तमः। श्रीभगवानुवाच तामसे चेति तां शृणु सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषः यो यश्चित्तः स एव सः। यजन्ते सात्विका देवान् यच्चरक्षंसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तान्। Hare Krishna, connection problem. Krishna. Hare Krishna, please unmute. Continue. कर्षयन्तशीरसं भूतग्राममचेतसः मां चैवान्तशरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां वेदमिमं शृणु। आयुसत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहारा सात्विकप्रियाः। कट्वं लल्लवनात्युष्ण तीक्ष्णरुचविदाहिनः आहारा राजश्रेष्ठाः दुःखशोकामयताः। भूतिपर्युषितं च यत् उच्छिष्टमेद्यं भोजनं तामसप्रियम्। अपलाकाञ्च विलग्नो यज्ञः दृष्टो य युज्यते यष्टमव्यमेवेति मनः समादाय स सात्विकः। अभिसन्धाय तु फलं वाक्यमपि चैव यत् विद्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं विहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्राज्ञ भोजनं शौचमा। Again muted.
I think her connection problem. Yes, who wants to continue? Hare Krishna. If anyone wants to continue, can message me. Radhika. Yes, Radhika. No, Ayush has already finished. No, he recited. Shweta KV. Yes, Shweta KV. Can you please unmute Shweta KV? Amrita Mataji. Or Navya KS. Navya KS, are you confident to recite? Yes. ಓದ್ತೀರಾ? ತಪ್ಪಿಲ್ಲದೆ? ಓದ್ತೀನಿ ಮಾತಾಜಿ. ತಪ್ಪಿಲ್ಲದೆ ಓದ್ತೀರಿ ತಾನೆ? ಹೌದು ಮಾತಾಜಿ. ಕಂಟಿನ್ಯೂ ಮಾಡಿ. ಅನುದ್ವೇಗಕರಂ ವಾಕ್ಯಂ ಸತ್ಯಂ ಪ್ರಿಯಹಿತಂ ಚ ಯತ್ ಸ್ವಾಧ್ಯಾಯಾಭ್ಯಾಸನಂ ಚೈವ ವಾಗ್ನಂ ತಪ್ಪ ಉಚ್ಯತೆ ಮನಃ ಪ್ರಸಾದಃ ಸೌಮ್ಯತ್ವಂ ಮೌನ್ಯಮಾತ್ಮ ವಿನಿಗ್ರಹ ಭಾವ ಸಂಶುದ್ಧಿರೀತ್ಯೇತತ್ ತಪೋಮಾನಸಮುಚ್ಯತೆ ಶ್ರದ್ಧಾಯ ಪರಯ ತಪ್ತಂ ತಪಸ್ತತ್ರಿವಿಧಂ ನರೈ ಅಪಾಲಕಾಂಕ್ಷಿಭಿರ್ಯುಕ್ತೈ ಸಾತ್ವಿಕಂ ಪರಿಚಕ್ಷತೆ. Continue, please. 1 minute, Mataji. Yes, Krishnaveni. Yes, Krishnaveni, please unmute and continue. She is not continuing, that's why. Yes, continue. From 18. Okay. From 18. अनुद्वेगकरं वाक्यं सत्ये प्रियहितश्चयत् स्वाध्यायाभ्यासनं चैव वाङ्मयं तप उच्यते मनःप्रसाद सौम्यत्वं मौनमात्म विनिग्रहः ಭಾವ ಸಂಶುದ್ಧಿ 16 ಅಲ್ಲಿ ಇದ್ದಾರೆ. yes, recite. ಭಾವ ಸಂಶುದ್ಧಿರಿತ್ಯೇತತ್ ತಪೋಮಾನಸಮುಚ್ಯತೆ ಶ್ರದ್ಧಯಾ ಪರಯಾ ತಪ್ತಂ ತಪಸ್ತತ್ ತ್ರಿವಿಧಂ ನರೈಃ ಅಪಲಾಕಾಂಕ್ಷಭಿರ್ಯುಕ್ತೈಃ ಸಾತ್ವಿಕಂ ಪರಿಚಕ್ಷತೆ ಸತ್ಕಾರಪಾನ ಪೂಜಾರ್ಥಂ ತಪೋದಂಬೇನ ಚೈವ ಯತ್ ಕ್ರಿಯತೆ ತದಹಿ ಪ್ರೋಕ್ತಂ ರಾಜಸಂ ಚಲಮಧ್ರುವಂ ಮೂಢಗ್ರಾಹೇನಾತ್ಮನೋ ಯತ್ ಪೀಡಯಾ ಕ್ರಿಯತೆ ತಪಃ ಪರಸ್ಯೋತ್ಸಾದನಾರ್ಥಂ ವಾ ತತ್ತಾಮಸಮುದಾಹೃತಂ ತಾತವ್ಯಮಿತಿ ಯದ್ದಾನಂ ದೀಯತೇನುಪಕಾರಿಣೇ ದೇಶೇ ಕಾಲೇ ಚ ಪಾತ್ರೇ ಚ ತದ್ದಾನಂ ಸಾತ್ವಿಕಂ ಸ್ಮೃತಂ ಯತ್ತು ಪ್ರತ್ಯುಪಕಾರಾರ್ಥಂ ಫಲಂ ಮುದ್ದಿಶ್ಯ ವಾ ಪುನಃ ದೀಯತೆ ಚ ಪರಿಕ್ಲಿಷ್ಟಂ ತದ್ದಾನಂ ರಾಜಸಂ ಸ್ಮೃತಂ ಆದೇಶ ಕಾಲೇ ಯದ್ದಾನಂ ಅಪಾತ್ರೇಭ್ಯಶ್ಚ ದೀಯತೆ ಅಸತ್ಕೃತಮವಜ್ಞಾತಂ ತತ್ತಾಮಸಮುದಾಹೃತಂ. ಓಂ ತತ್ಸತ್ ಇತಿ ನಿರ್ದೇಶೋ ಬ್ರಹ್ಮಣಸ್ತ್ರಿವಿಧ ಸ್ಮೃತಃ ಬ್ರಾಹ್ಮಣಸ್ತೇನ ವೇದಾಶ್ಚ ಯಜ್ಞಾಶ್ಚ ವಿಹಿತಾ ಪುರಾ ತಸ್ಮಾದೋನ್ಯುದಾಹೃತ್ಯ ಯಜ್ಞದಾನ ತಪಕ್ರಿಯಾಃ ಪ್ರವರ್ತಂತೆ ವಿಧಾನೋಕ್ತಾಃ ಸತತಂ ಬ್ರಹ್ಮವಾದಿನಾಂ ತದಿತ್ಯನಭಿಸಂಧಾಯ ಫಲಂ ಯಜ್ಞ ತಪಕ್ರಿಯಾಃ ದಾನಕ್ರಿಯಾಶ್ಚ ವಿವಿಧಾಃ ಕ್ರಿಯಂತೆ ಮೋಕ್ಷಕಾಂಕ್ಷಭಿಃ ಸದ್ಭಾವೇ ಸಾಧುಭಾವೇ ಚ ಸದಿತ್ಯೇತತ್ ಪ್ರಯುಜ್ಯತೆ ಪ್ರಶಸ್ತೆ ಕರ್ಮಾಣಿ ತಥಾ ಯಚ್ಛಬ್ದಪಾರ್ಥಯುಜ್ಯತೆ ಯಜ್ಞೇ ತಪಸಿ ದಾನೇ ಚ
स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्यवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असद्भिः उच्यते नो इह। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभाग योगो नाम सप्तदशोऽध्यायः। राम राम हरे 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 कृष्ण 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 हरे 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 राम हरे राम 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 हरे हरे राम राम हरे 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 कृष्ण हरे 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 राम हरे राम हरे राम राम हरे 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 कृष्ण हरे राम राम हरे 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 राम हरे राम हरे राम राम हरे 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 कृष्ण Hare. Yes, Poonam Kamath, please unmute. अथ अष्टादशोऽध्यायः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक्केशि निषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणा। त्याज्यं दोषवदित्येके कर्म प्राकुर्मनीषिणः यज्ञदान तपकर्म न त्याज्यमिति चापरे। निश्चयं शृणुमे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविध सम्प्रकीर्तितः। यज्ञदान तपकर्म न त्याज्यं कार्यमेव तत्। यज्ञोदानं तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्य च सन्न्यासः कर्मणो नोपपद्यते मोहातस्य परित्याग तामस परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन सङ्गं त्यक्त्वा फलं चैव स त्याग सात्विको मतः। न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी चिन्न संशयः। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः। यस्तु कर्मफलत्यागी स त्यागीत्यभिधीयते। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रीत्य न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ति प्रोक्तानि सिद्धये सर्वकर्मणाम्। अधिष्ठानां तथा कर्ता करणं च पृथग्विधं विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम्। शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः। तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः। यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि न स इमां लोकान् न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविध कर्म संग्रहः। ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदत प्रोच्यते गुणसंख्याने यथावच्छृणुतान्यपि सर्वभूतेषु यन्नेनैकं
भावमव्ययमीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकम् पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम् यत्तु कृष्णवदेकस्मिन् कार्ये सक्तमहैतुकम् अतत्पार्थवदल्पं च तत्तामसमुदाहृतं नियतं सङ्गरहितं अरागद्वेषतः कृतम् अफलप्रेप्सुना कर्म यतत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तदा तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष च पौरुषं मोहादारभ्यते कर्म यतत्तामसमुच्यते मुक्तसङ्गो नहं वादी धृत्युत्साहसमन्वितः सिद्ध्योर्निर्विकार कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सु लुब्धो हिंसात्मको शुचिः हर्षो शोकान्वितः कर्ता राजस परिकीर्तितः अयुक्त प्राकृतस्तब्ध शटो नैष्कृतितोलस विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धि सा पार्थ सात्विकी यया धर्मम् अधर्मं च कार्यं चाकार्यमेव च अयतावत् प्रजानाति बुद्धि सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश बुद्धि सा पार्थ तामसी धृत्यायया धारयते मन प्राणेन्द्रियक्रिया योगेनाव्यभिचारिण्या धृति सा पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्या धारयतेऽर्जुन प्रसंगेन फलकांक्षी धृति सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृति सा पार्थ तामसी सुखं त्विदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तं न निगच्छति यतदग्रे विषमिव परिणामे मृतपमम तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् हरे कृष्ण Hare Krishna. Saraja Babu, please unmute and start from 38. Okay, ma. विषयेन्द्रिय संयोगं यत्तदग्रहमृतोपम परिणामे विषमिव सत्सुखं राजसं स्मृतं यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्तं तत्तामसमुदाहृतं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तं यदेभिः सात्विभिर्गुणैः ब्राह्मणक्षत्रियाविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः तमोदमस्तपशौचं क्षान्तिरार्देवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो धृतिर्दाक्षं यद्ये चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषि गौरक्ष्य वाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरुतं
संसिद्धिं लभते नरः स्वे कर्म निर्वृत्तं सिद्धिं यथा विदन्ति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मार्थमनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भ हि दोषेण धूमेनाग्निरिवावृताः आसक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहा नैष्कर्म सिद्धिं परमां सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या पराः बुद्ध्या विशुद्धया युक्तोः धृत्यात्या आत्मानं नियम्य च शब्दादीनि परिशङ्ख्यास्ताक्त्या रागद्वेषो उदिश्य च विविक्तसेवी लघ्वाशी यथा वाक्काय मानसं ध्यानयोगोपरा नित्यं वैराग्यं समुपाश्रिताः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममं शान्तोः ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समं सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मामपि जानाति यावञ्चास्मि तत्त्वतः ततो मां ततो ज्ञात्वा वितते तदनन्तरं सर्वकर्माण्यापि सदा कुर्वाणो मत्प्रदापात्रयः मत्प्रसादमाप्नोति शाश्वतं पदमव्ययं चेतसा सर्वकर्माणि मयि सन्न्यस्तमत्परः बुद्धियोगमुपाश्रित्य मच्चित्तं सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात्यरिष्यसि अतः चेत्तमवकङ्कारान् नाशोष्यसि विनङ्क्षसि यदहङ्कारमाश्रित्य नायोऽस्ना इति मन्यसे मिथ्येषा व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धः स्वेन कर्मणा कर्तृं नेच्छसि यन्मयोपान्ये एषस्यावशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्ररूढानि मयया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याया ह्यतरं मया विमर्शेत दशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूय शृणु मे परमं वचः इष्टोऽसि मे दृढमृति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्त्योः मद्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते नातभ्रष्टाय न भक्ताय कदाचन न चाशुश्रवेद्व्याच्यं न च मां योग्यसूयति या इमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैश्यत्य संशयः न च तस्मान्विशेषु कस्मिन्ने पर्यकृत्तमः भविता न च मे तस्माद् अन्यः प्रियतरो भुवि अदेष्यते च इमं धर्मं संवादमावयोः ज्ञानयज्ञेन तेन हविष्यस्यामिति मे विमतिः श्रद्धावाननसूयश्च शृणु मयादपि यो नरः सोऽपि मुक्तः सुवा श्लोकान्
प्राप्नुयात् पुण्यकर्मणाम् कच्चिदेशत्रुतं पार्थ त्वयैकाग्राणचेतसा कच्चिदज्ञानसम्मोहं प्रदष्टस्ते धनञ्जयः अर्जुन उवाच नष्टो मोहं स्मृतिर्लब्ध्वा तत्प्रसादान्ययायिच्युतः स्थितोऽस्मिन् गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादामि मुमुष्टोषदम् अद्भुतं रोमहर्षणं व्यासप्रसादाच्युतवान् वितद्गुरु एतद्गृह्यतमं परं योगं योगेश्वरात्मा कृष्ण साक्षात्कारयतः स्मृयं राजन् संस्कृत्य संवादामिममद्भुतं केशवार्जुनयो पुण्यं पृष्ठामि च मुहुर्मुहुः तच्च संस्कृत्य रूपमद्यद्भुतं शरे मत्यद्भुतं हरेः विस्मयो मे महाराजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरो कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूति ध्रुवा नीतिर्मतिर्मम यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूति ध्रुवा नीतिर्मतिर्मम ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम 18 सम्पूर्णम्। हरे कृष्णा कृष्ण कृष्ण हरे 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 कृष्ण हरे राम कृष्ण कृष्ण हरे कृष्ण हरे राम हरे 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 राम हरे हरे राम हरे हरे राम हरे हरे राम राम हरे कृष्णा कृष्ण कृष्ण हरे राम हरे राम हरे हरे राम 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 हरे हरे राम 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 श्रील हरे प्रभुपाद कृष्ण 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 हरे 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 श्रीमद् भगवद गीता ग्रंथराज की जय, श्रील प्रभुपाद की जय, श्रील गुरुदेव की जय, अनंत कोटि वैष्णव वृंद की जय। Hare Krishna, dear devotees, thank you so much for joining with us for this recitation program. Special thanks to all the reciters. As all of you know that today is a very, very special day, Kartika Mas and Ekadashi day. Ekadashi. Hare Krishna. Yes, so any devotional service or activities we perform on Ekadashi day, so that would give immense benefits, especially today is Ekadashi and Kartika Ekadashi. Rama Hare Krishna. Yeah, it's very auspicious day for charity too. So as all of you know that ISKCON Mangalore is going to start the construction very shortly. So you can donate according to your capacity because today is very auspicious day. Many sevas are there. So from one brick to Mahamukhya Dharmadhikari sevas are there. According to your capacity, you can donate. Today is very auspicious to donate also. So those who wants to donate, you can leave your number in the chat box. I can send you the link and the details for donating, the details for donation for the temple construction. Hare Krishna. I'm going to send you the link through WhatsApp. Those who are interested to donate, you can leave your number in the chat box. Thank you so much. Hare Krishna. Thank you so much, Shobha Mataji, for your wonderful seva. Hare Krishna. Yes, Prabhuji is there online. Hare Krishna, Prabhuji. Hare Krishna, Prabhuji. Hare Krishna Mataji. Many have left the group by the time you joined. Yes, Prabhuji.
Hare Krishna, everybody. So very nice, all of you, to do one more yagna on Kartik Ekadashi to chant the Bhagavad Gita. Please continue doing. Seriously study Bhagavad Gita. Try to understand Bhagavad Gita. Many people say that, my life has changed, but actually whole miracle happened because of Bhagavad Gita. We didn't do anything. Gita is doing its work. So please seriously make a study of Bhagavad Gita. And very thank you all for participating in this program. Hare Krishna, Prabhuji. Thank you so much for giving us this seva. Hare Krishna. You can announce about Govardhan Puja, Prabhuji. Govardhan Puja, those who are in Mangalore particularly, or you want to come back from nearby places, also welcome. We have a huge function for Govardhan Puja. There is one of our congregation has a huge estate, some 250 acres estate. We have built also small Govardhan there, and every year we have a very beautiful celebration there. So particularly those who are in Mangalore nearby, it's a weekend anyway, but sometimes depends. Diwali day, it's not easy to go out. So if it is possible, you are welcome to join us. Hare Krishna. Our new batch is going to start from November 8th. Yeah, that is also there. They can work for registration. Here big kirtan is going on, so I was avoiding. Now, yes. Thank you so much, everyone. Hare Krishna. Yeah, we will arrange Mataji vehicles to go to her place from our temple to the. Yes, Prabhuji, I have posted in Mangalore group already. Let us see how many will come. Okay, Prabhuji, thank you so much. Hare Krishna, Hare Krishna. Prabhuji, you can stop live. Okay, I'll do that. You can